त्वं गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमिश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। देवदेवे गते तस्मिन् सोऽङ्गुष्ठाग्रनिपीडितां कृत्वा वसुमतीं राम संवत्सरमुपासत ऊर्ध्वबाहुर्निरालम्बो वायुभक्षो निराश्रयः अचलस्थानुवत् स्थित्वा रात्रिं दिवमरिन्दम अधः संवत्सरे पूर्णे सर्वलोकनमस्कृतः उमापतिः पशुपतिराजानम् इदमब्रवीत् प्रीतस्तेऽहं नरश्रेष्ठ करिष्यामि तव प्रियं शिरसा धारयिष्यामि शैलराजसुतामहं ततो हैमवती ज्येष्ठा सर्वलोकनमस्कृता तदा साति महद्रूपं कृत्वा वेगं च दुस्सहम् आकाशादपतत्राम शिवे शिव शिरस्युता अचिन्त्य यच्च सा देवी गंगा परमदुर्धरा विशाम्यहं हि पातालं स्रोतसा गुह्यशङ्करं तस्यावलेपनं ज्ञात्वा क्रुद्धस्तु भगवान् हरः तिरोभावयितुं बुद्धिं चक्रे त्रिनयनस्तदा सा तस्मिन् पतिता पुण्या पुण्ये रुद्रस्य मूर्धनि हिमवत्प्रतिमे राम जटामण्डलगह्वरे सा कथञ्चिन्महीं गन्तुं नाशक्नोद्यत्नमास्थिता नैव निर्गमनं लेभे जटामण्डलमोहिता तत्रैवावं भ्रमद्देवी संवत्सरगणान् बहून् तामपश्यन् पुनस्तत्र तपः परममास्थितः अनेन तोषितश्चाभूत् अत्यर्थं रघुनन्दन विससर्ज ततो गंगां हरो बिन्दुसरः प्रति तस्यां विसृज्यमानायां सप्तस्रोतांसि जज्ञिरे ह्लादिवी पावनी चैव नलिनी च तथा परा तिस्रः प्राचीं दिशं जग्मुः गङ्गास्यव जलाः शुभाः सुचक्षुश्चैव सीता च सिन्धुश्चैव महानदी तिस्रस्त्वेतादिशं जग्मुः प्रतीचीन्तु शुभोदकाः सप्तमी चान्वगात्तासां भगीरथमथो नृपं भगीरथोऽपि राजर्षिः दिव्यं स्यन्दनमास्थितः प्रायादग्रे महातेजाः गङ्गातं चाप्यनुव्रजत् गगनाच्चङ्करः शिरः ततो धरणिमाश्रिता व्यसर्पत जलं तत्र तीव्रशब्दपुरस्कृतं मत्स्यकच्छपसङ्घैश्च शिंशुमारगणैस्तदा पतद्भिस्पतितैश्चान्यैः व्यरोचत वसुन्धरा ततो देवर्षिगन्धर्वा यक्षाः सिद्धगणास्तदा व्यलोकयन्त ते तत्र गगनाद्गां गतां तथा विमानैर्नगराकारैः हयैर्गजवरैस्तथा पारिप्लवगतैश्चापि देवतास्तत्र विष्टिताः तदद्भुततमं लोके गङ्गापतनमुत्तमं दिदृक्षवो देवगणाः समीयुरमितौजसः सम्पतद्भिः सुरगणैः तेषां चाभरणौजसा शतादित्यमिवाभाति गगनं गततो यदं शिंशुमारोरगगणैः मीनैरपि च चञ्चलैः विद्युद्भिरव विक्षिप्तम् आकाशम् आभवत्तदा पाण्डरैः सलिलोत्पीडैः कीर्यमानैः सहस्रधा शारदाभ्रैरिवाकीर्णं गगनं हंससम्प्लवैः क्वचिद्रुततरं याति कुटिलं क्वचितायतं विनतं क्वचिदुद्भूतं क्वचिद्याति शनैः शनैः सलिलेनैव सलिलं क्वचिदभ्याहतं पुनः मुहुरोर्ध्वमुखं गत्वा पपात वसुधातलं
तच्छङ्करशिरोभ्रष्टं भ्रष्टं भूमितले पुनः व्यरोचत तथा तोयं निर्मलं गतकल्मषं तत्र देवर्षिगन्धर्वा वसुधातलवासिनः भवाङ्गपतितं तोयं पवित्रमिति मितिपस्पृशुः शापात् प्रपतिता ये च गगनाद्वसुधातलं कृत्वा तत्राभिषेकन्ते बभूवुर्गतकल्मषाः धूतपापाः पुनस्तेन तोयेनाथ शुभास्वता पुनराकाशमाविश्य स्वान् लोकान् प्रतिपेदिरे मुमुदे मुदितो लोकः तेन तोयेन भास्वत कृताभिषेको गङ्गायां बभूव विगतक्लमः भगीरथोऽपि राजर्षिः दिव्यं स्यन्द नमास्थितः प्रायादग्रे महातेजाः तं गङ्गापृष्ठतोऽन्वगाद् देवाः सर्षिगणाः सर्वे दैत्यदानवराक्षसाः गन्धर्वयक्षप्रवराः सकिन्नरमहोरगाः सर्वाश्चाप्सरसो गामा भगीरथरथानुगां गङ्गामन्वगमन्प्रीताः सर्वे जलचराश्च ये यतो भगीरथो राजा ततो गङ्गा यशस्विनी जगामसरितां श्रेष्ठा सर्वपापविनाशिनी ततो हि जमानस्य जह्नोरद्भुतकर्मणः गङ्गा सम्प्लावयामास यज्ञवाटं महात्मनः तस्यावलेपनं ज्ञात्वा क्रुद्धो यज्वातु राघव अपि बच्च जलं सर्वं गङ्गायाः परमाद्भुतं ततो देवगणाः स गन्धर्वा ऋषयश्च सुविस्मृताः पूजयन्ति महात्मानं जह्नुं पुरुषसत्तमं गङ्गां चापि नयन्ति स्म दुहितृत्वे महात्मनः ततस्तुष्टो महातेजा श्रोत्राभ्याम् असृजत् पुनः तस्माज्जह्नुः सुता गङ्गा प्रोच्यते जाह्नवीति च जगाम च पुनर्गङ्गा भगीरथरथानुगा सागरं चापि सम्प्राप्ता सा सरित्प्रवरा तदा रसातलमुपागच्छत् सिद्ध्यर्थं तस्य कर्मणः भगीरथोऽपि राजर्षिः गङ्गामादाय यत्नतः पितामहान् भस्मकृतान् अपश्यद्दीनचेतसः अथ तद्भस्मनां राशिं गङ्गासलिलमुत्तमं प्लावयद्धूतपाप्मानः स्वर्गं प्राप्ता रघूत्तमा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 43 सर्गः एतत्फलं सीतारामचन्द्रस्वामी पादार्पणमस्तु। हरिः ओम्। Yes.